ब्रह्माण्यग्निनियं यज्ञनियमिति यज्ञानियं अग्निर्वसुजुर्भव आदित्यायव तेजो भव विष्णुरिव श्रीमान् भव ब्रह्माविराविर्भव आविराविर्भव धान्यं धनं वशं बहुपुत्रलाभकं शतसंवत्सरं दीर्घमायुः अस्मिन् ग्रामे अस्मिन् राष्ट्रे अस्मिन् देशे क्षामराम्बर महामारी अग्निराजचोरभय दुर्भिक्ष निवारणोऽस्तु सस्य सुवृष्टिसिद्धिरस्तु लोककल्याणसिद्धिरस्तु अयं धर्मः उत्तरोत्तराभिवृद्धिरस्तु धर्मस्य जयोस्तु अधर्मस्य नाशोस्तु प्राणिषु सद्भावनास्तु विश्वस्य कल्याणमस्तु श्रीराम जय जय राम हरि కింద కాదు పైకి రా అడుగు అడిగి పైకి రా ఆ పిల్లల్ని తీసుకొస్తాడంట పైకి తీసేగా That's